श्री कृष्ण गोविंद गोपाल की जय। अब श्री गोपाल सहस्त्रनाम प्रारंभ। कस्तूरी तिलकम ललाट पटले वक्ष स्थले कौस्तुभम नासाग्रे वर्मोत्कम करतले वेणु करे कंकणम सर्वांगे हरचंदनम सुललितम कंठे च मुक्तावली गोपित्री प्रविष्टो विजयते गोपाल चूड़ामणि। कुलेन्दीवरकान्तिमिन्दुवदनं बरहावतंसं प्रियं श्रीवत्साकमुदार कौस्तुभधरं पीताम्बरं सुन्दरं गोपीनां नयनोत्परार्चिततनुं गोपसङ्घावृतं गोविन्दं कलवेणुनपादनपरं दिव्याङ्गं भूषं भजे। ओम कलीं देव कामदेव काम बीज शिरोमणि श्री गोपालो महीपाल सर्ववेदांत पारगा धरणी पालको धन्य पुंडरीक सनातनः गोपतिर्भूपति शास्ता प्रहता विश्वतो मुखः आदिकर्ता महाकर्ता महाकाल प्रतापवान जगज्जीवो जगद्धाता जगद्भर्ता जगद्दसुः मत्स्यो भीमः कुभर्ता हर्ता माराह मूर्तिमाना नारायणो ऋषिकेशो गोविंदो गरुड़ध्वजा गोकुलिंदो महाचंद्र सर्वरी प्रियकारकः कमला मुखलोलाक्ष पुंडरीक स्वभावः दुर्भाषा कपिलो भौमा सिंधु सागर संगमः गोविंदो गोपति गोत्र कालिंदी प्रेम पूर्वकः गोपस्वामी गोकुलेन्द्रो गोवर्धन वरप्रदः नंदादि गोकुलदाता दाता दारिद्र भंजनः सर्वमंगल दाता च काम प्रदायका आदिकर्ता महीभर्ता सर्वसागर सिंधुजः गजगामी गजोद्धारी कामी कामला निधि कलंकरहित चंद्रो विश्वास्यो विश्वोत्तमः मालाकार कृपाकार कोकिलास्वर भूषण रामो नीलांबरो देवो हली दुर्दमर्दनः सहस्रासपुरी भेक्ता महामारी विनाशनः शिव शिवक्तो भेक्ता वा प्रेम पूरचक पूजकः कुमारी वरदायी च वरेण्यो मीनकेतनः नरो नारायणो धीरो राधा तिरुधारधि श्रीपतिः श्रीनदी श्रीमान मापति प्रतिराजाः वृंदापति कुलग्रामी धामी ब्रह्म सनातनः रेवती रमणो रामश्चंचलचारुलोचनः रामायण सरियं रामो राम श्रीपतिः सर्वरः सर्वरी सर्व सर्वत्र शुभदायकः राधा राधेता राधी राधा चित्र प्रमोदकः राधारित्र सुखोवेतो राधा मोहन तत्परः राधा वशीकरो राधा हृदयां भजो जसपटपदः राधालिंगन सम्मोहो राधा नर्तक कौतुकः राधा सज्जात सप्रीतो राधा कामल कामल फलप्रदः वृंदा कोकनिधि कोक शोक विनाशकः चंद्रापति चंद्रपति चंद्रकोदंड भंजनः रामो दासरथि रामो भृगुवंशो दुभ आत्मा रामो जितक्रोधो मोहो मोहान्धभञ्जनः वृषभानर्भवो भावकाश्यपि करुणानिधि कोलहालो हली हाली हली हलधरप्रियः राधा मुखांज मार्तंडो भास्करो रवि विधु विधाता वर्णो वारणो वारिणी प्रियः रोहिणी हृदयानंदो वसुदेवात्मजो बलिः नीलांबरो रोहिणियो जरासिंधवधो अमलः नागो नावाम्भो वृद्धो वीरः वरदो बली गोपदो विजयी विद्वान् विपिष्ट सनातनः परशुराम वज्रग्राही वरग्राही श्रृंगलः दमघोष्टोद्देष्टा च रथग्राही सुदर्शनः वीरपत्नी सहस्राता जराव्याध विधातकः द्वारकावात सत्पको हुतासन वरप्रदः यमुनाबेर संहारी नीलांबरधरम प्रभु विमूसरासनो धन्वी गणेशो गणनायका लक्षणो लक्षणो लक्ष्मणो लक्षणो लक्ष्यो रक्ष्यो वंश विनाशन वामनो वामनी भूतो वामनो वामनारोह यशोदानंद कर्ता यमलार्जुन मुक्तिदः उलुखली महामानी तामध्वाय ही समीहि भक्तानुकारी भगवान केशवो अचलाधारका केशिहा मधुहा मोही वृषासुर विघातकः असरासुर विनाशी च पूतना मोक्षदायका कुब्जा विनोदी भगवान कंस मृत्युर्महामखी अश्वमेघो वाजपेहो गोमेधो नरमेधवानः कंदर कोटिलावण्य चंद्र कोटि। सुशीतलः रविकोटिप्रतीकाशो वायुकोटिटिम्माहवल ब्रह्मा ब्रह्माण्डकर्ता च कमलावाञ्छितप्रद कमली कमलाश्व कमला मुखलोलुपः कमला व्रतधारी च कमललाभ पुरंदरः। सौभाग्याधिकचित्तो अमहामही मदोत्कट तारकारी श्रुत्राता मारीच मोक्ष भात्कारकः विश्वामित्र प्रियो दान्तो रामो राजीवलोचनः लंकाधिपकुलधंसी विभीषण परप्रदः सीतानंद करो रामो वीरो वारिदिवे वंदना खरदूषण संहारी कसाकेत पुरवासनः चंद्रावल्लीपति कुलकेशि कंस वधोमरः माधवो मधुआ माधवी माधवी को माधवो मधु मुंजाट बीगाह मानो धेनुकारि धर्मात्मजः बंसीवट बिहारी च गोवर्धन वनाश्रः तथा तालवत नोददेशी भांडरी वन खंडखः तृणावर्त कथाकारी वृषभान सुतापति राधा प्राण शंभो राधा वदनाम्बुज धूव्रतः गोपीरंजन देवज्ञो लीलाकमल पूजितः क्रीड़ा कमल संदेहो गोपिका प्रीतिरंजनः रज्जको रज्जनो रंगो रंगी रंग महीरुहा कामः कामार्दि भक्तोऽयं पुराण पुरुषः कविः नारदो देवलो भीमो बालो बालमुखाम्बुजः आम्बज्जो ब्रह्म साक्षी च योगी दत्तवरो मुनिः सृषभ पर्वतो ग्रामो नंदी पवनवल्लभः पद्मनाभः सुरेश्रेष्ठो ब्रह्मा रुद्रो अभिभूषितः गणानां प्राणकर्ता च गणेशो गृहीलो ग्रही गणाश्रयो गणाध्यक्षो क्रोडीकृत जगत्त्रियः यादवेन्द्रो द्वारकेन्द्रो मथुरावल्लभो धुरी भ्रमकर कुंतली कुंती सुतरक्षी महामखी यमुना वरदाता च काश्यपस्य वरप्रदः शंखचूड़बधुद्धामो गोपीक्षण तत्परः पंचजन्य करो रामोत्तरामो वनयोजयः। फाल्गुनो फाल्गुनो सखो बृहादबधकारकः रुक्मिणी प्राणनाथश्च सत्यभामा प्रियंकरः कलवृक्षो महावृक्षो दानवृक्षो महाफल अंकुशो घूमरो भामको भामको भ्रामको हरि सरल स्वास्थ्यो वीरो यदुवंशी शिवात्मकः प्रदमनो बलकर्ता च प्रहर्ता दैत्यः प्रभु महाधनो महावीरो वनमाल विभूषणः तुलसीदास सौभाण्ड्यो जालंधर विनाशनः सरसूर्यो मृत्तण्डश्च भास्करो विश्वपूजितः रावित्समोहा वहिनश्च वाण्डवो वनमालः दैत्यपरविनाशी च गरुडाग्रजः गोपीनाथो महानाथो वृन्दानाथो विरोधकः प्रपञ्जी पञ्चरूपश्च ललागोवमस्य गोपितः गंगा च यमुना रूपो गोदा वेत्रवती तथा कावेरी नर्मदा तापी गंडकी सरयूस्ततः राजस्तस्तामस सत्वी सर्वांगी सर्वलोचनः सुदामयो मृतमयो गो योगिनी वल्लभः शिवः वृद्धो वृद्धमता दृष्टो विष्णुर्जी सचीपतिः बंसी वंशधरो लोको विलोको मोहनासनः रवरावो रवो रावो बालो बाल बालबलाहकः शिवो रुद्रो नलो नीलो लांगुली लांगलाश्रियः पार्धः पावनो हंसो हंसारूढ़ो जगत्पतिः मोहिनी मोहिनो माया महामायी महामखी वृषो वृषा कपि काल काली दमनकारकः कुब्जा भाग्यप्रदो वीरो रजकच्छकारकः कोमलो वारणो राजा जलजो जलधारकः हारकः सर्वपापगणः परमेष्टि पितामहः खड्गधारी कृपाकारी राधारमण सुंदरः द्वादशराण्ड संभोगी शेषनागफणालयः कामः श्यामः सुखः श्रीदः श्रीपति श्रीनधिकृतिः हरिहरो नरो नारो नरोत्तम ईशुप्रियः गोपाली चित्तहर्ता च कर्ता संसार तारकः आदिदेवो महादेवो गौरी गुरुनाश्रयः साधुरमाधुर्विधुधाता त्राता क्रूरपरायणः रोलम बीच हयग्रीवो वानरारिविनाश्रः वनं वनी वनाध्यक्षो महावैद्यो महामुनि। स्मन्तकमणि प्रज्ञो विघ्न विघातकः गोवर्धनो वर्धनीयो वर्धनी वर्धन प्रियः वरदन्यो वरदन्यो वरदी वारदन्य सुमुख प्रियः वरदित्यो वृद्धको वृन्दाकजन प्रियः गोपाल रमणी भर्ता साम कुष्ठ विनाशनः रुक्मिणी हरणं प्रेम प्रेमी चंद्रावलीपतिः श्रीकर्ता विश्वभर्ता च नरो नारायणो बलि गणो गणातिशुसेव दत्तात्रेयो महामुनिः व्यासो नारायणो दिव्यो बव्यो भावुकधारकः स्वश्रिय शिवं भद्रं भावुकं भविकं शुभं शुभात्मकं शुभं शास्ता प्रशास्ता वेगनादः ब्रह्मांड देवो दीनानुमुद्धारकरणक्षम क्षमः कृष्णकमलपत्राचः कृष्णकमलोचनः कृष्णकामी सदा कृष्णः समस्तप्रियकारकः नंदी नंदी महानंदी मानो मानदकः क्ली मिली हिली गिली गोली गोलांड्यो गुंगुलिः गुग्गुली मारकी साकी भट्ट पिपल्लक कृतिः मलेच्छा कालहर्ता च यशोदा यस्य च एव च यच्युतं केशवो विष्णु हरि सत्यो जनार्दनः हंसो नारायणो नीलो नीलो भक्तपरायणः जानकी वल्लभो रामो विरामो विघ्ननाशनः सहस्राश्रुम महानो भ्रीर्वारुदधिः समुद्रो विद्धिकूपारः पारावार सरित्पतिः गोकुलानंदकारी च प्रतिज्ञा परिपालकः सदा रामः कृपा रामो महारामो धनुर्धरः पर्वतः पर्वतकारो गयो गेयो द्विजप्रियः कमलास्वस्तरो रामो रामायण प्रवर्तकः धौर्दिव्यो दिवसो दिव्यो भव्यो भविव्यापः पार्वती भाग्य सहितो भ्राता लक्ष्मी विलासवाना विलासी सासी सर्वी गर्भी गर्भितलोचनः मुरारिलोर्धर्मज्ञो जीवनो जीवनान्तकः यमो यमारी यमनो यामी याम विधायकः बंसुली पांसुली पांसु पांडुजमर वल्लभः ललता चंद्र कमाली माली मालाम्बुजस्राय अंबुजाक्षो महायक्षो दक्षत्यन्तामणिः प्रभु मरणेन्द्रेणश्चैवः केदारो बद्रीश्रियः बद्रीवन संप्रीतो व्यास सत्यवती सुतः अमरारिनिहन्ता च सुधा सिन्दुरी उदुदयः चंद्रो रवि शिवशूली चक्री चैव गदाधरः श्रीकर्ता श्रीपति श्रीदः श्रीदेवो देवकी सुतः श्रीपति पुंडरी काच पद्मनाभो जगत्पति वासुदेवो अप्रियात्मा केशवो गरुड़ध्वजा नारायण परम धाम देवदेवो महेश्वरः चक्रपाणि कलार्पूर्णो देववेद्यो दयानिधि भगवान भगवान सर्वभूतेषु गोपाल सर्वपालकः अनंतो निर्गुणो नित्यो निर्विकल्पो निरंजनः निराधारो निराकारो निराभावो निराश्रः पुरुषः प्राणवातीतो मुकुंद परमेश्वरः लक्षणावणि सार्वभौमो वैकुंठो भक्तवत्सलः विष्णुर्दामोदरो कृष्णो माधवो मधुराधिपतिः देवकी गर्भसम्भूतो यशोदावत्सलो हरि शिव संकट सम्मूर्भूतनाथो दिव्यस्वततिः अव्यः धर्मज्ञो निर्मलो निरूपद्रवः निर्वाणनायको नित्यो नीले जितमूत्सनिर्भः कालाक्ष्य सर्वज्ञ कमलारूप तत्परः श्री पीतवासा वसुदेव प्रियात्मजः नंदो गोपकुमार्यो नवनीतासन प्रभु पुराण पुरुषो श्रेष्ठो शंखपाणि सुविक्रमः अनिरुद्धचक्रतः सार्वपाणिश्चतुर्भुजः गदाधर सुरार्तिघ्नो गोविन्दो नन्दकायुधः वृन्दावनचरः शौरिवेणुवद्यविशारदः तृणावर्कान्तो भीमसासो भूविक्रमः शकटासुरसंहारी बकासुरविनाशनः धेनुकासुरसंहारी पूतनारी केसरी पितामहो गुरु साक्षी प्रत्यगात्मा सदाशिवः अप्रियम प्रभु प्रायज्ञो प्रियवक्तसपनवर्धनः धन्यो मान्यो भवो भावो धीर शांतो जगद्गुरु अंतर्यामीश्वरो दिव्यो देवज्ञो देवता गुरु क्षीरावदिश्यनो धाता लक्ष्मी वालक्षणाग्रज धात्रीपति मे आत्मा चंद्रशेखर पूजितः। लोक साक्षी जगच्छु पुण्य चारित्र कीर्तन कोटि मनवंत सौंदर्यो जगन्मोहन विग्रह मंदस्मतस्मो गोपो गोपकारि परिवेष्टितः फुलारविंदनयन रचाचूडाध्रिसूदनः इंदी वरदलश्यामो बहिर्वाहावतंसक मुरली निंदाहंदो विद्या माल्यव्यम राश्रः सुखपोलयुग सुभग्युगलः सुललाटक कमुग्रीवो विलासाक्षो लक्ष्मी वाच्युभल्लक्षण पीनवक्षाश्च्युप्रवाहोश्चुमूर्तिसिद्विक्रमः कलङ्करहित शुद्धो दुष्टशस्त्रु निर्वहः किरीटकुण्डलधरं कटकाङ्गतपन्मण्डितः मुद्रिकाभरणोपेतः कटिसूत्रविराजितः मञ्जीरजितपदः सर्वाभरणभूषितः विन्यस्तापादयुगलो दिव्यमङ्गलविग्रहः गोपिका नयनानन्द पूर्णचन्द्रनिभाननः समस्त जगदानंद सुंदरो लोकनंदनः यमुना तीर संचारी राधामंतव्योह गोपनारी प्रियो दांतो गोपी वस्त्रा वस्त्र पारका प्रारक श्रृंगार मूर्ति श्री धामा तारको मूल कारणः सृष्टि संरक्षणोपाय क्रूरा श्रुभिवंजनः नरकासुर संहारी मुरारी वेदमदनः आदित्य प्रियो दैत्यभीतश्चन्द्रशेखरः चरासंद कुलध्वंसी कंसारति सुविक्रमः कुण्डिश्लोक कीर्तन्यो यादवेन्द्रो जगन्मतु रुक्मिणी रमणं सत्यभामा जाम्बन्तं प्रियः मित्रविन्दा नागनिच लक्ष्मणा सुरक्षितः सुधाकर कुले जातो अनंत प्रबल विक्रमः सर्वसौभाग्य संपन्नो द्वारकायमु विस्तृतः भद्रासुर सुतानाथो नीलाम्बो मनुष्य विग्रह सहस्रो स्वर्ण सहस्रीशो भोगमोक्षेकदायकः वेदांत वेद्यः सवेघ्यो वेघ्यो ब्रह्मांड नायकः गोवर्धनो नाथः सर्वदी वदयापरः मूर्तिमानसर्भूतात्मा आत्मा त्राणपरायणः सर्वज्ञ सर्वसुलभः सर्वशास्त्र विशारदः षण्योणीश्वर संपन्नः पूर्णकामो धुरंधरः महानुभावो कैवल्यदायको लोकनायकः आदिमत्याहन्त्य शुद्ध सात्विग्रह अस्मान समस्तात्मा शरणागत वत्सल उत्पत्सिंह संहार कारणं सर्वकारणं गंभीर सर्वभावज्ञ सच्चिदानंद विग्रह विश्वस्केन सत्यसंध सत्यवाक सत्यविक्रमः सत्यव्रतः सत्यरतः सर्वधर्मपरायणः आपन्नार्थ प्रसन्नो द्रौपदी मानरक्षकः कन्दर्पजनकः प्राज्ञो जगन्नाटके हे भव भक्तिवश्यो गुणातीतः सर्वेश्वरप्रदायकः धमघोषुद्वेषी बाणबाहुविखण्डनः भीमभक्तिप्रदो दिव्यं कौरवान्यनाशनः कौन्तेयप्रियबन्धुश्च पार्थस्यन्दनसंसारथिः नारसिंहो महावीर स्तंभजातो महाबलः प्रह्लादवरदः सत्यो देवपूज्यो भयंकरः उपेन्द्र इंद्रावरजो वामनो बलिवन्दनः गजेन्द्रवरदः स्वामी सर्वदेव नमस्कृतः शेषर्यङ्कसैनो वेनते अथोद्यति अभ्याहतबलेश्वसम्पन्न पूर्णमानसः योगेश्वर साक्षी क्षेत्रक्षो ज्ञानदायकः योगी हतपंकजावासो योगमाया समन्वितः नादबिन्दो कलातीतश्युत्वफलप्रदः सुवर्णामार्गसञ्चारी देह ईशान्तसंसितः देहेन्द्रियमनः प्राणसाक्षी चेतः प्रसादकः सूक्ष्मः सर्वगतो देही ज्ञान परणगोचरः तत्त्वत्रायात्मको वक्तः कुण्डली समुपाश्रितः ब्रह्माण्ड सर्वधर्मज्ञ शान्तो दान्तो गतक्लमः श्रीनिवास। सदानंदो विश्वमूर्ति महाप्रभु सहस्रशीर्षा पुरुषो सहस्राक्ष सहस्रपातः। समस्त भुवनाधार समस्त प्राण रक्षक समस्त सर्वधामो गोपिका प्राणवल्लभ नित्य उत्सवो नित्य सौख्यो नित्य श्री मंगलः बहुर्चार्तो जगन्नाथ वैकुंठधापुधारभिः पूर्णानंद घनीभूतो गोपभेषदो हरि कलाप कुसुम श्यामः कोमला शांत विग्रह गोपांगनाभ्रांतो वृंदावनस्माश्रः वेणुवार्धश्रेष्ठ देवानां हितकारकः बालक्रीडा समाक्तो नवनीतस्य तस्करः गोपाकामिनिजार्चो जारि शिखामणिः। परज्योति पराकाश पराभास परिपुष्पटः अष्टाक्षरो मंत्रो व्यापको लोक पावनः सप्तकोटि महामंत्र शेखरो देवशेखरः विज्ञान ज्ञान संधानस्तजोर्षि जगत्पतिः भक्तलोक प्रसन्नात्मा भक्तमंदा विग्रह भक्त दारिद्र्यदमनो भक्तानाम प्रियदायक भक्ताधीन मना पूज्यो भक्तलोक शिवंकरः भक्ताभीष्टप्रद सर्वभक्त घोग निकंतनः अपार करुणा सिंधु भगवान भक्त तत्परः इति मानुषादि संमितं गोपाल सहस्र संपूर्णः। श्री कृष्ण गोविंद गोपाल भगवान की जय हो। राधा रानी सरकार की जय हो। हनुमान जी महाराज की जय हो। बाराबुड़ा सिद्धनगरम जी महाराज की जय हो। यहाँ के आनंद की जय हो। पुजारी महाराज की जय हो। जय जय श्री सीताराम। जय जय श्री राधे श्याम।